श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीसुन्दरराजकवचस्तोत्रम् अथ श्रीसुन्दरराजकवचस्तोत्रप्रारम्भः। वन्दे सुन्दरराजानमिन्दराभूमिनायकं बृन्दारकगणैर्वन्दचिन्ताता भीष्टदायकं सोमच्छन्दविमानस्थं मध्ये तुरगवाहनं मण्डूकवरदं देवं सुन्दरं प्रणतोऽस्म्यहं। सुन्दररायतभुजं भजामहे वृक्षषण्डमयमद्रिमास्थितं यत्र सुप्रतितनुपुरापगा तीर्थमर्तितफलप्रदं विदुः। अथ श्रीसुन्दरराजकवच महामन्त्रम्। अस्य श्रीसुन्दरराजकवचस्तोत्रमहामन्त्रस्य विकनस ब्रह्मर्षिः अनुष्टुप् छन्दः। श्रीसुन्दरराजो देवता। ओं बीजं श्रीं शक्तिः ह्रीं कीलकं मम सुन्दरराजप्रसादसिद्ध्यर्थे जपे विनियोगः। ओं नमो भगवते श्री सुन्दरराजाय अंगुष्ठाभ्यां नमः। ओं नमो भगवते श्री वृषभाद्रिवासिने तर्जनीभ्यां नमः। ओं नमो भगवते देवशिखामणये मध्यमाभ्यां नमः। ओं नमो भगवते परमस्वामिने अनामिकाभ्यां नमः। ओं नमो भगवते प्रयोगचक्रिणे कनिष्ठिकाभ्यां नमः। ओं नमो भगवते सर्वसम्पत्कराय करतलकरपृष्ठाभ्यां नमः। ओं नमो भगवते श्री सुन्दरराजाय हृदयाय नमः। ओं नमो भगवते श्री वृषभाद्रिवासिने शिरसे स्वाहा। ओं नमो भगवते देवशिखामणये शिखायै वषट्। ओं नमो भगवते श्री परमस्वामिने कवचाय हुं। ओं नमो भगवते प्रयोगचक्रिणे नेत्रत्रयाय वौषट्। ओं नमो भगवते सर्वसम्पत्कराय अस्राय फट्। भूर्भुवस्सुव रोमिति दिग्बन्धः। अथ ध्यानं मञ्जीराभ्यां लसत्पादं काञ्च्या राजत्कटीतटं श्रीवत्सहारकेयूरैः कौस्तुभेन विराजितं यज्ञसूत्रञ्च तुलसी मालाधृतभुजान्तरं रत्नकुण्डलशोभाढ्य कर्णद्वन्द्वमनोहरं सर्वलक्षणलक्षिण्यं सुशीर्म मकुटोज्ज्वलं सुन्दरस्य च सौन्दर्यं वन्दे सुन्दरनायकं। पीताम्बरं वरदशीतलदृष्टिपातम् आजानुलम्बिभुजमायतकर्णपाशं श्रीमन्महावनगिरीन्द्रनिवासदीक्षं लक्ष्मीधरं किमपि वस्तु ममाविरस्तु। सुन्दरं सुन्दरभुजं परमस्वामिनं हरिं श्रीभूमिनीलारमणं वृषाद्रीश नमाम्यहम्। अथ रक्षाविधिः। प्राच्यां मे सुन्दरः पातु आग्नेयां गरुडध्वजः दक्षिणे पातु देवेशो नैऋत्यां पातु विश्वदृक् वारुण्यां वरदः पातु वायव्यां पातु वामनः त्रिविक्रमोत्तरं पातु चैशान्त्या पातु केशवः ऊर्ध्वं मे पातु गोविन्दः ऋषिकेशस्तथाह्यद्यः परितः पातु मे शार्की चान्तार्नारायणो मम शेषशायी शिरः पातु फालं भक्तजनप्रियः नासां रसाधिपः पातु श्रोत्रौ रात्रिचरान्तकः दृशो मे पुण्डरीकाक्षः चिबुकं करुणानिधिः दशनान् पातु दैत्यारिः जिह्नां वाचं शिखास्तदा परमेष्टि च पात्वोष्टौ कपोलो करिरक्षकः कण्ठं वैकुण्ठवासी मे वक्षो वृषगिरीश्वरः भुजौ मे सुन्दरभुजः पाणि मे पार्थसारथिः नकान् पातु महावीरः अमेयात्माङ्गुलीर्मम पक्षीन्द्रवाहन कच्छौ कृष्णिं त्रैलोक्यरक्षकः क्षीराब्धिशायी पार्श्वो मे पृष्ठं मे कमटीवपुः नाभिं मे पद्मनाभश्च कटिं कैटभनाशनः वनाद्रिनिलयो मध्यं मूरु दामोदरो मम जानुनी जन्मः पातु जङ्गे शङ्कासि पद्मधृत् पादो मे परमस्वामी शुभाङ्गः पातु मे गुलीः पार्ष्णे शतमकस्तोत्री नकरान्मे हिरण्मयः माधवः पातु मे गाने सर्वदेवाशिखामणिः चर्माण्यस्तीनि रोमाणि मांसानि रुधिराणि च अनन्तः पातु मे बाह्नं परितोयन्तराणि च शुद्धात्मा दिवसे बुद्धिं मंगलांगो मनो मम वाचं वाणीपतिस्तुत्यो प्राणान् सुंदरवल्लभः इंद्रियाणि च सर्वाणि शरीराणि हरिर्मम सूर्यात्मा दिवसे पातु सोमात्मा निशि सर्वदा
उभयोः सन्ध्ययोः पातु चोग्रसि ह्योऽसुरासुह्यत् वराह पातु भूमौ मां जले जलचरप्रभुः विपिने पातु गोपालः शैले दशरथीषु धृत् आस्थाने कामजनकः यात्रादौ मे जनार्दनः दिक्षु सर्वासु कार्येषु सर्वभूतहिते रतः मित्रं पातु श्रियं पातु सौमित्रे रग्रजो मम भूतराक्षसयच्छेभ्यः क्षुद्रेभ्यः पातु मौसली क्षयशूलातिसारेभ्यः कष्टेभ्यो भूतमारिणः अपस्मारज्वरादिभ्यः पातु मां भक्तवत्सलः शार्गी गदाधरः पातु चक्री पातु महाबलः बलध्वंसी च मे पातु जागरे शयने सदा इत्याह भगवान् ब्रह्मा नारदाय महात्मने। इदं श्रुत्वा महाप्राज्ञः नारदो मुनिसत्तमः स्वशिष्येभ्यश्च सर्वेभ्यो ह्युपदेशं करोति सः बहवो ऋषयश्चेदं जप्त्वा स्वयफलङ्गताः इत्याश्चर्यकरं दिव्यं कवचं यो जपन् सदा फलश्रुतिः सर्वान् कामान् आप्नोति विष्णुसायुज्यमाप्नुयात् सुन्दराख्यस्य कवचं यो वा भूतकलेबरे न रोगो न भयं क्वापि न भूतप्रेतबाधकः न शक्यो बाधितुं लोकैः सर्वत्र विजये भवेत् महारणे सभामध्ये चोरव्याघ्रसमूहके यस्मरन् सुन्दरभुजं तत्क्षणात् जयमश्नुते वज्रेणापि च भिद्यन्ते हरेर्नाममृतात् प्लुताः पुत्रार्थे लभते पुत्रान् धर्मार्थे धर्मम् अश्नुते कामार्थे काममाप्नोति धनार्थे लभते धनान् जयार्थे जयमाप्नोति वश्यार्थे वश्यमाप्नुयात् न भयं राक्षसेभ्यश्च रोगार्थो मुच्यते रुजः रात्रौ च कवचं जप्त्वा दुःस्वप्नाद्रिद्रियस्खलात् श्रीवश्यं शत्रुवश्यश्च राजवश्यं मृगादिभिः वाक्सिद्धिं कायसिद्धिंश्च मनःसिद्धिं च विन्दति सप्तकोटिमहामन्त्रं बहुयत्नेन सिद्धिदं सुन्दरेशस्य कवचं शीघ्रसिद्धिप्रदं शुभम् इति श्रीसुन्दरराजकवचस्तोत्रं समाप्तम्।